गजवदन अष्टकस्तोत्रम्। गजवदन गणेशं त्वं विभो विश्वमूर्ते, हरसि सकलविघ्नान् विघ्नराजप्रजानां। भवति जगति पूजा पूर्वमेव त्वदीया, वरद वरकृपालो चन्द्रमौले प्रसीद। सपदि सकलविघ्नां यान्ति दूरे दयालो, तव शुचिरुचिरं स्यान्नाम संकीर्तनं चेत्। अत इह मनुजास्त्वां सर्वकार्ये स्मरन्ति, वरद वरकृपालो चन्द्रमौले प्रसीद। सकलदुरितहन्तुः स्वर्गमोक्षादिदातुः, सुररिपुवधकर्तुः सर्वविघ्नप्रहर्तुः। तव भवति कृपातो शेषसम्पत्तिलाभो, वरद वरकृपालो चन्द्रमौले प्रसीद। तव गणपगुणानां वर्णने नैव शक्ता, जगति सकलवन्दा शारदा सर्वकाले। तदितरमनुजानां का कथा बालदृष्टे, वरद वरकृपालो चन्द्रमौले प्रसीद। बहुतरमनुजैस्ते दिव्यनाम्नां सहस्रैः, स्तुतिहुतिकरणेन प्राप्यते सर्वसिद्धिः। विधिरयमखिलो वै तन्त्रशास्त्रे प्रसिद्धः, वरद वरकृपालो चन्द्रमौले प्रसीद। त्वदितरदिह नास्ते सच्चिदानन्दमूर्ते, इति निगदति शास्त्रं विश्वरूपं त्रिनेत्र। त्वमसि हरिरतत्वं शङ्करस्त्वं विधाता, वरद वरकृपालो चन्द्रमौले प्रसीद। सकलसुखदमायाया त्वदीया प्रसिद्ध, शशधरधरसूने त्वं तया क्रीडसाः। नट इव बहुवेषं सर्वदा संविधाय, वरद वरकृपालो चन्द्रमौले प्रसीद। भवैः पुरतस्ते पात्ररूपेण भर्तः, बहुविधनरलीलां त्वां प्रदर्श्याशु याचे। सपति भवसमुद्रान् मां समुद्वारयस्व, वरद वरकृपालो चन्द्रमौले प्रसीद। अष्टकं गणनाथस्य भक्त्या यो मानवः पठेत्, तस्य विघ्नाः प्रणश्यन्ति गणेशस्य प्रसादतः।